अथ श्री गणेशसहस्रनामस्तोत्रम्। ॐ मुनिरुवाच कथं नाम्नां सहस्रं तं गणेश उपदिष्टवान् शिवदं तन्ममाचक्ष्व लोकानुग्रहतत्पर। ब्रह्मोवाच देवः पूर्वं पुरारातिः पुरत्रयजयोद्यमे अनर्चनाद् गणेशस्य जातो विघ्नाकुलः किल। मनसा स विनिर्धार्य ददृशे विघ्नकारणं महागणपतिं भक्त्या समभ्यर्च्य यथाविधि विघ्नप्रशमनोपायम् अपृच्छत परिश्रमं सन्तुष्टः पूजया शम्भोर्महागणपतिः स्वयं सर्वविघ्नप्रशमनं सर्वकामफलप्रदं ततस्तस्मै स्वयं नाम्नां सहस्रमिदमब्रवीत्। ध्यानम्। गजवदनमचिन्त्यं तीक्ष्णदंष्ट्रं त्रिनेत्रं बृहदुदरमशेषं भूतिराजं पुराणम् अमरवरसुपूज्यं रक्तवर्णं सुरेशं पशुपतिसुतमीशं विघ्नराजं नमामि। रक्ताम्भोधिस्तपोतोल्लसदरुणसरोजादिरूढं त्रिनेत्रं पाशं चैवाङ्कुशाख्यं परशुमभयदं बाहुभिर्धारयन्तम् शक्त्या युक्तं गजास्यं पृथुतरजठरं सिद्धिबुद्धिसमेतं रक्तं चन्द्रार्धमौलिं सकलभयहरं विघ्नराजं नमामि। ॐ श्रीमहागणपतिरुवाच ॐ गणेश्वरो गणक्रीडो गणनाथो गणाधिपः एकदन्तो वक्रतुण्डो गजवक्त्रो महोदरः लम्बोदरो धूम्रवर्णो विकटो विघ्ननाशनः सुमुखो दुर्मुखो बुद्धो विघ्नराजो गजाननः भीमः प्रमोद आमोदः सुरानन्दो मदोत्कटः हेरम्बः शम्बरः शम्भुर्लम्भकर्णो महाबलः नन्दनो लम्पटो भीरुर्मेघनाथो गणञ्जयः विनायको विरूपाक्षो वीरशूरवरप्रदः महागणपतिर्बुद्धिप्रियः क्षिप्रप्रसादनः रुद्रप्रियो गणाध्यक्ष उमापुत्रो घनाशनः कुमारगुरुरीशानपुत्रो मूषकवाहनः सिद्धिप्रियः सिद्धिपतिः सिद्धः सिद्धिविनायकः अविघ्नस्तुम्बुरुः सिंहवाहनो मोहिनीप्रियः कटङ्कटो राजपुत्रः शाकलः संमितो मितः कूष्माण्डसामसम्भूतिर्दुर्जयो धूर्जयो जयः भूपतिर्भुवनपतिर्भूतानां पतिरव्ययः विश्वकर्ता विश्वमुखो विश्वरूपो निधिर्गुणः कविः कवीनां ऋषभो ब्रह्मण्यो ब्रह्मवित्प्रियः ज्येष्ठराजो निधिपतिर्निधिप्रियपतिप्रियः हिरण्मयपुरान्तस्थः सूर्यमण्डलमध्यगः कराहतिध्वस्तसिन्धुसलिलः पूषदन्तभित् उमाङ्ककेलिकुतुकी मुक्तिदः कुलपावनः किरीटी कुण्डलीहारी वनमाली मनोमयः वैमुख्यहत दैत्यश्रीः पादाहतिजितक्षितिः सद्यो जातस्वर्णमुञ्जमेखली दुर्निमित्तहृत् सुस्वप्नहृत्प्रसहनो गुणीनादप्रतिष्ठितः सुरूपः सर्वनेत्राधिवासो वीरासनाश्रयः पीताम्बरः खण्डरथः खण्डवैशाखसंस्थितः चित्राङ्गश्यामदशनो भालचन्द्रो हविर्भुजः योगाधिपस्तारकस्थः पुरुषो गजकर्णकः गणाधिराजो विजयस्थिरो गजपतिध्वजी देवदेवः स्मरः प्राणदीपको वायुकीलकः विपश्चिद्वरदो नादो नादभिन्नमहाचलः वराहरदनो मृत्युञ्जयो व्याघ्राजिनाम्बरः इच्छाशक्तिभवो देवत्राता दैत्यविमर्दनः शम्भुवक्त्रोद्भवः शम्भुकोपः शम्भुहास्यभूः शम्भुतेजा शिवाशोकहारी गौरी सुखावहः
उमाङ्गमलजो गौरी तेजो भूस्वर्धुनी भवः यज्ञकायो महानादो गिरिवर्ष्माशुभाननः सर्वात्मा सर्वदेवात्मा ब्रह्ममूर्धाककुप्श्रुतिः ब्रह्माण्डकुम्भश्चिद्व्योमभालः सत्यशिरोरुहः जगज्जन्मलयोन्मेष निमेषोऽग्न्यर्कसोमदृक् गिरीन्द्रैकरदो धर्मा धर्मोष्टः सामबृंहितः ग्रहर्क्षदशनो वाणी जिह्वो वासवनासिकः भ्रूमध्य संस्थितकरो ब्रह्मविद्यामदोदकः कुलाचलांसः सोमार्क घण्टो रुद्रशिरोधरः नदीनदभुजः सर्पाङ्गुलीकस्तारकानकः व्योमनाभिः श्रीहृदयो मेरुपृष्ठोर्नवोदरः कुक्षिस्थयक्षगन्धर्व रक्षः किन्नरमानुषः पृथ्वीकटिसृष्टिलिङ्गः शैलोरुर्दस्रजानुकः पातालजङ्घो मुनिपात्कालाङ्गुष्ठस्त्रयीतनुः ज्योतिर्मण्डललाङ्गूलो हृदयालाननिश्चलः हृत्पद्मकर्णिकाशाली वियत्केलिसरोवरः सद्भक्तध्याननिगडः पूजावारिनिवारितः प्रतापी काश्यपो मन्ता गणकोविष्टपी बली यशस्वी धार्मिको जेता प्रथमः प्रमथेश्वरः चिन्तामणिर्द्वीपपतिः कल्पद्रुमवनालयः रत्नमण्डपमध्यस्थो रत्नसिंहासनाश्रयः तीव्राशिरोद्धृतपदो ज्वालिनी मौलिलालितः नन्दानन्दितपीठश्रीर्भोगदो भूषितासनः सकामदायिनी पीठस्फुरदुग्रासनाश्रयः तेजोवती शिरोरत्नं सत्यानित्यावतंसितः सविघ्ननाशिनी पीठः सर्वशक्त्यम्बुजालयः लिपिपद्मासनाधारो वह्निधामत्रयालयः उन्नतप्रपदो गूढगुल्पः संवृतपाष्णिकः पीनजङ्गश्लिष्टजानुस्थूलोरुः प्रोन्नमत्कटिः निम्ननाभिस्थूलकुक्षिः पीनवक्षा बृहद्भुजः पीनस्कन्धः कम्बुकण्ठो लम्बोष्ठो लम्बनासिकः भग्नवामरदस्तुङ्ग सव्यदन्तो महाहनुः ह्रस्वनेत्रत्रयः शूर्पकर्णो निबिडमस्तकः स्तबकाकारकुम्भाग्रो रत्नमौलिर्निरङ्कुशः सर्पहारकटीसूत्र सर्पयज्ञोपवीतवान् सर्पकोटीरकटकः सर्पग्रैवेयकाङ्गदः सर्पकक्षोदराबन्धः सर्पराजोत्तरच्छदः रक्तो रक्ताम्बरधरो रक्तमालाविभूषणः रक्तेक्षणो रक्तकरो रक्तताल्वोष्ठपल्लवः श्वेतश्वेताम्बरधर श्वेतमालाविभूषणः श्वेतातपत्ररुचिर श्वेतचामरवीजितः सर्वावयवसम्पूर्णः सर्वलक्षणलक्षितः सर्वाभरणशोभाढ्यः सर्वशोभासमन्वितः सर्वमङ्गलमाङ्गल्यः सर्वकारणकारणम् सर्वदेववरशार्ङ्गी बीजपूरी गदाधरः शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः किरीटी कुण्डलीहारी वनमाली शुभाङ्गदः इक्षुचापधरः शूली चक्रपाणिः सरोजभृत् पाशीधृतोत्पलशाली मञ्जरीभृत्स्वदन्तभृत् कल्पवल्लीधरो विश्वाभयदैककरो वशी अक्षमालाधरो ज्ञानमुद्रावान्मुद्गरायुधः पूर्णपात्रीकम्बुधरो विधृताङ्कुशमूलकः करस्थाम्रफलश्च्युत कलिकाभृत्कुठारवान् पुष्करस्थस्वर्णघटी पूर्णरत्नाभिवर्षकः भारती सुन्दरी नाथो विनायकरतिप्रियः महालक्ष्मी प्रियतमः सिद्धलक्ष्मी मनोरमः रमारमेश पूर्वाङ्गो दक्षिणो मामहेश्वरः महीवराह वामाङ्गो रतिकन्दर्प पश्चिमः
आमोदमोदजननः सम्प्रमोदप्रमोदनः संवर्धितमहावृद्धिर्वृद्धिसिद्धिप्रवर्धनः दन्तसौमुख्यसुमुखः कान्तिकन्दलिताश्रयः मदनावत्याश्रिताङ्घ्रिः कृतवैमुख्यदुर्मुखः विघ्नसम्पल्लवः पद्मः सर्वोन्नतमदद्रवः विघ्नकृण्णिं न चरणो द्राविणी शक्तिसत्कृतः तीव्रा प्रसन्ननयनो ज्वालिनी पालितैकदृक् मोहिनी मोहनो भोगदायिनी कान्तिमण्डनः कामिनी कान्तवक्त्रश्रीरधिष्ठितवसुन्धरः वसुधारामदोन्नादो महाशङ्खनिधिप्रियः नमद्वसुमती माली महापद्मनिधिः प्रभुः सर्वसद्गुरुसंसेव्य शोचिष्केशहृदाश्रयः ईशानमूर्धा देवेन्द्रः शिखः पवननन्दनः प्रत्युग्रनयनो दिव्यो दिव्यास्त्रशतपर्वधृक् ऐरावतादिसर्वाशा वारणो वारणप्रियः वज्राद्यस्तः परिवारो घनचण्डसमाश्रयः जया जय परिकरो विजया विजयावहः अजयार्चितपादाब्जो नित्यानन्दवनस्थितः विलासिनी कृतोल्लासः शौण्डी सौन्दर्यमण्डितः अनन्तानन्तसुखदः सुमङ्गलः ज्ञानाश्रयः क्रियाधार इच्छाशक्तिनिषेवितः सुभगा संश्रितपदो ललिताश्रयः कामिनी पालनः कामिनी केलिलालितः सरस्वत्याश्रयो गौरी नन्दन श्रीनिकेतनः गुरुगुप्तपदो वाचा सिद्धो वागीश्वरीपतिः नलिनी कामुको वामा रामो ज्येष्ठा मनोरमः रौद्री मुद्रितपादाब्जो हुम्बीजस्तुङ्गशक्तिकः विश्वादिजननत्राण स्वाहा शक्तिसकीलकः अमृताब्धिकृतावासो मदघूर्णितलोचनः उच्छिष्टोच्छिष्टगणको गणेशो गणनायकः सार्वकालिकसंसिद्धिर्नित्यसेव्यो दिगम्बरः अनापायोऽनन्तदृष्टिरप्रमेयो जरामरः अनाविलो प्रतिहतिरच्युतोऽमृतमक्षरः अप्रतर्क्योक्षयो जय्यो नाधारो नामयो मलः अमेयसिद्धिरद्वैतम् अघोरोऽग्निसमाननः अनाकारोऽब्धिभूम्यग्निबलग्नो व्यक्तलक्षणः आधारपीठमाधार आधाराधेयवर्जितः आखुकेतन आशापूरक आखुमहारतः इक्षुसागरमध्यस्थ इक्षुभक्षणलालसः इक्षुचापातिरेकश्रीरिक्षुचापनिषेवितः इन्द्रगोपसमान श्रीरिन्द्रनीलसमद्युतिः इन्दीवरदलश्याम इन्दुमण्डलमण्डितः इद्मप्रिय इडाभाग इडावानिन्दिराप्रियः इक्ष्वाकुविघ्नविध्वंसी इति कर्तव्यतेप्सितः ईशानमौलिरीशान ईशानप्रिय इतिहा ईशनात्रयकल्पान्त ईहामात्रविवर्जितः उपेन्द्र उडुभृन्मौलिर्उडुनाथकरप्रियः उन्नतानन उत्तुङ्ग उदारस्त्रिदशाग्रणीः ऊर्जस्वानुष्मलमद ऊहापोहदुरासदः ऋग्यजुस्सामनयन ऋद्धिसिद्धिसमर्पकः ऋजुचित्तैकसुलभो ऋणत्रयविमोचनः लुप्तविघ्नस्वभक्तानां लुप्तशक्तिः सुरद्विषाम् लुप्तश्रीर्विमुखार्चानां लूताविस्फोटनाशनः एकारपीठमध्यस्थ एकपादकृतासनः येजिताखिलदैत्यश्रीर्येधिताखिलसंश्रयः ऐश्वर्यनिधिरैश्वर्यम् ऐहिकामुष्मिकप्रदः ऐरं मदसमोन्मेष ऐरावतसमाननः ओङ्कारवाच्य ओङ्कार ओजस्वानौषधीपतिः औदार्यनिधिरौद्धत्य धैर्य औन्नत्यनिस्समः
अङ्कुशः सुरनागाणाम् अङ्कुशाकारसंस्थितः असमस्तविसर्गान्तपदेषु परिकीर्तितः कमण्डलुधरः कल्पः कपर्दी कलभाननः कर्मसाक्षी कर्मकर्ता कर्मा कर्मफलप्रदः कदम्बगोलकाकारः कूष्माण्डगणनायकः कारुण्यदेहः कपिलः कथकः कटिसूत्रभृत् खर्व खड्गप्रियः खड्ग खान्तान्तस्थगनिर्मलः खल्वाटशृङ्गनिलयः खट्वाङ्गी खदुरासदः गुणाढ्यो गहनो गद्यो गद्यपद्यसुधार्णवः गद्यगानप्रियो गर्जो गीतगीर्वाणपूर्वजः गुह्याचाररतो गुह्यो गुह्यागमनिरूपितः गुहाशयो गुडाब्धिस्थो गुरुगम्यो गुरुर्गुरुः घण्टाघर्घरिकामाली घटकुम्भो घटोदरः ङकारवाच्यो ङाकारो ङाकाराकारशुण्डभृत् चण्डश्चण्डेश्वरश्चण्डी चण्डेशश्चण्डविक्रमः चराचरपिता चिन्तामणिश्चर्वणलालसः छन्दश्चन्दोद्भवश्चन्दो दुर्लक्ष्यश्चन्दविग्रहः जगत्योनिर्जगत्साक्षी जगदीशो जगन्मयः जप्यो जपपरो जाप्यो जिह्वा सिंहासनप्रभुः सर्वत्खण्डोल्लसद्धान झङ्कारी भ्रमराकुलः टङ्कारस्फारसंरावष्टङ्कारमणिनूपुरः ठद्वयी पल्लवान्तस्थ सर्वमन्त्रेषु सिद्धिदः डिण्डिमुण्डो डाकिनीशो डामरो डिण्डिमप्रियः ढक्कानिनादमुदितो ढौको डुण्डिविनायकः तत्त्वानां प्रकृतिस्तत्त्वं तत्त्वं पदनिरूपितः तारकान्तरसंस्थानस्तारकस्तारकान्तकः स्थाणुस्थाणुप्रियस्थाता स्थावरं जङ्गमं जगत् दक्षयज्ञप्रमथनो दाता दानं दमोदया दयावान् दिव्यविभवो दण्डभृद्दण्डनायकः दन्तप्रभिन्नाभ्रमालो दैत्यवारणधारणः दंष्ट्रालग्नद्वीपघटो देवार्थनृगजाकृतिः धनं धनपतेर्बन्धुर्धनदो धरणीधरः ध्यानैकप्रकटो ध्येयो ध्यानं ध्यानपरायणः ध्वनिप्रकृतिचीत्कारो ब्रह्माण्डावलिमेखलः नन्द्यो नन्दिप्रियो नादो नादमध्यप्रतिष्ठितः निष्कलो निर्मलो नित्यो नित्यानित्यो निरामयः परं व्योम परं धाम परमात्मा परं पदं परात्परः पशुपतिः पशुपाशविमोचनः पूर्णानन्दः परानन्दः पुराणपुरुषोत्तमः पद्मप्रसन्नवदनः प्रणताज्ञाननाशनः प्रमाणप्रत्ययातीतः प्रणतार्तिनिवारणः फणिहस्तः फणिपतिः फूत्कारः फणितप्रियः बाणार्चिताङ्घ्रियुगलो बालकेलिकुतूहली ब्रह्मार्चितपदो ब्रह्मचारी बृहस्पतिः बृहत्तमो ब्रह्मपरो ब्रह्मण्यो ब्रह्मवित्प्रियः बृहन्नादार्घ्यचीत्कारो ब्रह्माण्डावलिमेखलः भ्रूक्षेपदत्तलक्ष्मीको भर्गो भद्रो भयापहः भगवान् भक्तिसुलभो भूतिदो भूतिभूषणः भव्यो भूतालयो भोगदाता भ्रूमध्यगोचरः मन्त्रो मन्त्रपतिर्मन्त्री मदमत्तो मनोमयः मेखलाहीश्वरो मन्दगतिर्मन्दनिभेक्षणः महाबलो महावीर्यो महाप्राणो महामनाः यज्ञो यज्ञपतिर्यज्ञगोप्ता यज्ञफलप्रदः यशस्करो योगगम्यो याज्ञिको याजकप्रियः रसो रसप्रियो रस्यो रञ्जको रावणार्चितः राज्यरक्षाकरो रत्नगर्भो राज्यसुखप्रदः लक्षो लक्षपतिर्लक्ष्यो लयस्थो लड्डुकप्रियः लासप्रियो लास्यपरो लाभकृल्लोकविश्रुतः वरेण्यो वह्नि वदनो वन्द्यो वेदान्तगोचरः विकर्ता विश्वतश्चक्षुर्विधाता विश्वतोमुखः
वामदेवो विश्वनेता वज्रिवज्रनिवारणः विवस्वद्बन्धनो विश्वाधारो विश्वेश्वरो विभुः शब्दब्रह्म शमप्राप्य शम्भुशक्तिगणेश्वरः शास्ताशिखाग्रनिलयः शरण्यः शम्बरेश्वरः षट्ऋतु कुसुमस्रग्वि षडाधारः षडक्षरः संसारवैद्यः सर्वज्ञः सर्वभेषज भेषजम् सृष्टिस्थितिलयक्रीडः सुरकुञ्जरभेदकः सिन्दूरितमहाकुम्भः सदसद्भक्तिदायकः साक्षी समुद्रमथनः स्वयं वेद्य स्वदक्षिणः स्वतन्त्रः सत्यसङ्कल्पः सामगानरथः सुखी हंसो हस्ति पिशाचीशो हवनं हव्यकव्यभुक् हव्यं हुतप्रियो हृष्टो हृल्लेखा मन्त्रमध्यगः क्षेत्राधिपः क्षमाभर्ता क्षमा क्षमपरायणः क्षिप्रक्षेमकरः क्षेमानन्दः क्षोणीसुरद्रुमः धर्मप्रदोऽर्थदः कामदाता सौभाग्यवर्धनः विद्याप्रदो विभवदो भुक्तिमुक्तिफलप्रदः आभिरूप्यकरो वीरश्रीप्रदो विजयप्रदः सर्ववश्यकरो गर्भदोषः पुत्रपौत्रदः मेधादः कीर्तिदः शोकहारी दौर्भाग्यनाशनः प्रतिवादिमुखस्तम्भो हृष्टचित्तप्रसादनः पराभिचारशमनो दुःखः बन्धमोक्षदः लवस्त्रुटिकलाकाष्ठा निमेषस्तत्परक्षणः घटीमुहूर्तप्रहरो दिवानक्तमहर्निशम् पक्षो मासद्वयनाब्द युगं कल्पो महालयः राशिस्तारातिथिर्योगो वारः करणमंशकम् लग्नं होराकालचक्रं मेरुः सप्तर्षयो ध्रुवः राहुर्मन्दः कविर्जीवो बुधो भौमः शशिरविः कालसृष्टिस्थितिर्विश्वं स्थावरं जङ्गमं जगत् भूरा भोग्निर्मरुद्व्योमा हुङ्कृतिः प्रकृतिः पुमान् ब्रह्मा विष्णु शिवो रुद्र ईशः शक्ति सदाशिवः त्रिदशाः पितरः सिद्धा यक्षा रक्षांसि किन्नराः सिद्धविद्याधरा भूता मनुष्याः पशवः खगाः समुद्राः सरितः शैला भूतं भव्यं भवोद्भवः साङ्ख्यं पातञ्जलं योगं पुराणानि श्रुतिस्मृतिः वेदाङ्गानि सदाचारो मीमांसा न्यायविस्तरः आयुर्वेदो धनुर्वेदो गान्धर्वं काव्यनाटकं वैखानसं भागवतं मानुषं पाञ्चरात्रकं शैवं पाशुपतं कालामुखं भैरवशासनम् शाक्तं वैनायकं सौरं जैनमार्हतसंहिता सदसद्व्यक्तमव्यक्तं सचेतनमचेतनं बन्धो मोक्षसुखं भोगो योगः सत्यमनुर्महान् स्वस्ति हुंफत्स्वदा स्वाहा श्रौषड्वौषड्वशन्नमः ज्ञानं विज्ञानमानन्दो बोधः संवित्समो समः एक एकाक्षराधार एकाक्षरपरायणः एकाघ्रतीरेकवीर एकोणेकस्वरूपधृक् द्विरूपो द्विभुजो द्व्यक्षो द्विरदो द्विपरक्षकः द्वैमातुरो द्विवदनो द्वन्द्वहीनो द्वयातिगः त्रिधा मात्रिकरस्त्रेता त्रिवर्गफलदायकः त्रिगुणात्मा त्रिलोकादिस्त्रिशक्तिशस्त्रिलोचनः चतुर्विधवचो वृत्ति परिवृत्तिप्रवर्तकः चतुर्बाहुश्चतुर्दन्तश्चतुरात्मा चतुर्भुजः चतुर्विधोपायमयश्चतुर्वर्णाश्रमाश्रयः चतुर्थी पूजनप्रीतश्चतुर्थी तिथिसम्भवः पञ्चाक्षरात्मा पञ्चात्मा पञ्चास्यः पञ्चकृत्तमः पञ्चाधारः पञ्चवर्णः पञ्चाक्षरपरायणः पञ्चतालः पञ्चकरः पञ्चप्रणवमातृकः पञ्चब्रह्ममयस्फूर्तिः पञ्चावरणवारितः पञ्चभक्षप्रियः पञ्चबाणः पञ्चशिखात्मकः षट्कोणपीठः षट्चक्रधामा षड्ग्रन्थिभेदकः
षडङ्गध्वान्तविध्वंसी षडङ्गुलमहाह्रदः षण्मुखः षण्मुखभ्राता षट्शक्तिपरिवारितः षड्वैरिवर्गविध्वंसी षडूर्मी भयभञ्जनः षट्तर्कदूरः षट्कर्मा षड्गुणः षड्रसाश्रयः सप्तपातालचरणः सप्तद्वीपोरुमण्डलः सप्तस्वर्लोकमुकुटः सप्तसप्तिवरप्रदः सप्ताङ्गराज्यसुखदः सप्तर्षिगणवन्दितः सप्तच्छन्दोनिधिः सप्तहोत्रः सप्तस्वराश्रयः सप्ताब्धिकेलिकासारः सप्तमातृनिषेवितः सप्तच्छन्दोमोदमदः सप्तच्छन्दोमखप्रभुः अष्टमूर्तिर्ध्येयमूर्तिरष्टप्रकृतिकारणम् अष्टाङ्गयोगफलभृद् अष्टपद्राम्बुजासनः अष्टशक्तिसमानश्रीरष्टैश्वर्यप्रवर्धनः अष्टपीठोपपीठश्रीरष्टमातृसमावृतः अष्टभैरवसेव्योऽष्टवसुवन्द्योऽष्टमूर्तिभृत् अष्टचक्रस्फुरन्मूर्तिरष्टद्रव्यहविप्रियः अष्टश्रीरष्टसामश्रीरष्टैश्वर्यप्रदायकः नवनागासनाध्यासी नवनिध्यनुशासितः नवद्वारपुरावृत्तो नवद्वारनिकेतनः नवनाथमहानाथो नवनागविभूषितः नवनारायणस्तुल्यो नवदुर्गानिषेवितः नवरत्नविचित्राङ्गो नवशक्तिशिरोधृतः दशात्मको दशभुजो दशदिक्पतिवन्दितः दशाध्यायो दशप्राणो दशेन्द्रियनियामकः दशाक्षरमहामन्त्रो दशाशाव्यापि विग्रहः एकादशमहारुद्रैस्तुतश्चैकादशाक्षरः द्वादश द्विदशाष्टादिर्दोर्दण्डास्त्रनिकेतनः त्रयोदशभिधा भिन्नो विश्वदेवाधिदैवतम् चतुर्दशेन्द्रवरदश्चतुर्दशमनुप्रभुः चतुर्दशात्यविद्याद्यश्चतुर्दश जगत्पतिः साम पञ्चदशः पञ्चदशी सीतांशुनिर्मलः तिथि पञ्चदशाकार स्थित्या पञ्चदशाचितः षोडशाधारनिलय षोडशस्वरमातृकः षोडशान्तपदावास षोडशेन्दुकलात्मकः कला सप्तदशी सप्तदश सप्तदशाक्षरः अष्टादशद्वीपपतिरष्टादश पुराणकृत् अष्टादशौषधिसृष्टिरष्टादशविधिस्मृतः अष्टादशलिपिव्यष्टि समष्टिज्ञानकोविदः अष्टादशान्नसम्पत्तिरष्टादशविजातिकृत् एकविंशः पुमानेकविंशत्यङ्गुलिपल्लवः चतुर्विंशतितत्त्वात्मा पञ्चविंशाख्यपूरुषः सप्तविंशतितारेशः सप्तविंशतियोगकृत् द्वात्रिंशद्भैरवाधीशश्चतुस्त्रिंशन् महाह्रदः षट्त्रिंशत्तत्त्वसम्भूतिरष्टत्रिंशत्कलात्मकः पञ्चाशत् विष्णुशक्तिशः पञ्चाशन्मातृकालयः द्विपञ्चाशद्वपुश्रेणी त्रिषष्ट्यक्षरसंश्रयः पञ्चाशदक्षरश्रेणी पञ्चाशद्रुद्रविग्रहः चतुष्षष्टिमहासिद्धियोगिनी वृन्दवन्दितः नमदेकोनपञ्चाशन्मरुद्वर्गनिरर्गलः चतुष्षष्ट्यर्थनिर्णेता चतुष्षष्टिकलानिधिः अष्टषष्टिमहातीर्थक्षेत्रभैरववन्दितः चतुर्नवतिमन्त्रात्मा षण्णवत्यधिकप्रभुः शतानन्दः शतधृतिः शतपत्रायतेक्षणः शतानीकः शतमखः शतधारावरायुधः सहस्रपत्रनिलयः सहस्रफणिभूषणः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सहस्रनाम संस्तुत्य सहस्राक्षबलापकः दशसाहस्रफणिभृत् फणिराजकृतासनः अष्टाशीतिसहस्राद्य महर्षिस्तोत्रपाठितः लक्षाधारप्रियाधारो लक्षाधारमणोमयः चतुर्लक्षजपप्रीतश्चतुर्लक्षप्रकाशकः चतुरशीतिलक्षाणां जीवानां देहसंस्थितः
कोटिसूर्यप्रतीकाशः कोटिचन्द्रांशुनिर्मलः शिवोद्भवाद्यष्टकोटिवैनायकधुरन्धरः सप्तकोटिमहामन्त्रमन्त्रितावयवद्युतिः त्रयस्त्रिंशत्कोटिसुरश्रेणीप्रणतपादुकः अनन्तदेवतासेव्यो ह्यनन्तशुभदायकः अनन्तनामानन्तश्रीरनन्तोऽनन्तसौख्यदः अनन्तशक्तिसहितो ह्यनन्तमुनिसंस्तुतः अनन्तमुनिसंस्तुत ॐ नम इति वैनायकं नाम्नां सहस्रमिदमीरितम् इदं ब्राह्मे मुहूर्ते वै यः पठेत् प्रत्यहं नरः करस्थं तस्य सकलम् ऐहिकामुष्मिकं सुखम् आयुरारोग्यमैश्वर्यं धैर्यं शौर्यं बलं यशः मेधा प्रज्ञा धृतिः कान्तिः सौभाग्यमतिरूपता सत्यं दया क्षमा शान्तिर्दाक्षिण्यं धर्मशीलता जगत्संवननं विश्वसंवादो वेदपाटवम् सभापाण्डित्यमौदार्यं गाम्भीर्यं ब्रह्मवर्चसम् औन्नत्यं च कुलं शीलं प्रतापो वीर्यमार्यता ज्ञानं विज्ञानमास्तिक्यं स्थैर्यं विश्वातिशायिता धनधान्याभिवृद्धिश्च सकृदस्य जपाद् भवेत् वश्यं चतुर्विधं नृणं जपादस्य प्रजायते राज्ञो राजकलत्रस्य राजपुत्रस्य मन्त्रिणः जप्यते यस्य वश्यार्थे सदा सस्तस्य जायते धर्मार्थकाममोक्षाणामनायासेन साधनं शाकिनी डाकिनी रक्षो यक्षो रगभयापहम् साम्राज्यसुखदं चैव समस्तरिपुमर्दनम् समस्तकलहध्वंसी दग्धबीजप्ररोहणम् दुःस्वप्नशमनं क्रुद्ध स्वामि चित्तप्रसादनं षट्कर्माष्टमहासिद्धि त्रिकालज्ञानसाधनं परकृत्यप्रशमनं परचक्रविमर्दनं सङ्ग्राममार्गे सर्वेषाम् इदमेकं जयावहम् सर्ववन्ध्यत्वदोषघ्नं गर्भरक्षैककारणं पठ्यते प्रत्यहं यत्र स्तोत्रं गणपतेरिदम् देशे तत्र न दुर्भिक्षं ईदयो दुरितानि च न तद्गेहं जहाति श्रीर्यत्रायं जप्यते स्तवः क्षयकुष्ठप्रमेहार्षो भगन्तर विशूचिकाः गुल्मं प्लीहानमश्मानमतिसारं महोदरं कासं श्वासमुदावर्तं शूलशोकादिसम्भवम् शिरोरोगं वमिंहिकां गण्डमालामरोचकं वातपित्तकफद्वन्द्व त्रिदोषजनितज्वरम् आगन्तुं विषमं शीतमुष्णं चैकाहिकादिकम् इत्याद्युक्तमनुक्तं वा रोगदोषादिसम्भवं सर्वं प्रशमयत्याशु स्तोत्रस्यास्य सकृज्जपः प्राप्यतेऽस्य जपात् सिद्धिस्त्रीषु द्रैः पतितैरपि सहस्रनाम मन्त्रोऽयं जपितव्यः शुभाप्तये महागणपते स्तोत्रं सकामः प्रजपन्निदम् इच्छया सकलान् भोगान् उपभुज्येह पार्थिवान् मनोरथफलैर्दिव्यैर्व्योमयानैर्मनोरमैः चन्द्रेन्द्रभास्करोपेन्द्र ब्रह्मशर्वादिसद्मसु कामरूपः कामगतिः कामदः कामदेश्वरः भुक्त्वा यथेप्सितान् भोगान् अभीष्टैः सह बन्धुभिः गणेशानुचरो भूत्वा गणो गणपतिप्रियः नन्दीश्वरादिसानन्दैर्नन्दितः सकलैर्गणैः शिवाभ्यां कृपया पुत्र निर्विशेषं च लालितः शिवभक्तः पूर्णकामो गणेश्वरवरात् पुनः जातिस्मरो धर्मपरः सार्वभौमोऽभिजायते निष्कामस्तु जपन्नित्यं भक्त्या विघ्नेश तत्परः योगसिद्धिं परां प्राप्य ज्ञानवैराग्यसंयुतः निरन्तरे निराबाधे परमानन्दसंज्ञिते विश्वोत्तीर्णे परे पूर्णे पुनरावृत्तिवर्जिते लीनो वैनायके धाम्नि रमते नित्यनिर्वृते यो नामभिर्हुतैः दत्तैः पूजयेदर्चयेन्नरः राजानो वश्यतां यान्ति रिपवो यान्ति दासताम्
तस्य सिद्ध्यन्ति मन्त्राणां दुर्लभाश्चेष्टसिद्धयः मूलमन्त्रादपि स्तोत्रम् इदं प्रियतमं मम नभस्ये मासि शुक्लायां चतुर्थ्यां मम जन्मनि दूर्वाभिर्नामभिः पूजां तर्पणं विधिवच्चरेत् अष्टद्रव्यैर्विशेषेण कुर्याद् भक्तिसु संयुतः तस्येप्सितं धनं धान्यम् ऐश्वर्यं विजयो यशः भविष्यति न सन्देहः पुत्रपौत्रादिकं सुखम् इदं प्रजपितं स्तोत्रं पठितं श्रावितं श्रुतं व्याकृतं चर्चितं ध्यातं विमृष्टमभिवन्दितम् इहामुत्र च विश्वेषां विश्वैश्वर्यप्रदायकम् स्वच्छन्दचारिणाप्येष येन सन्धार्यते स्तवः स रक्ष्यते शिवोद्भूतैर्गणैरध्यष्टकोटिभिः लिखितं पुस्तकस्तोत्रं मन्त्रभूतं प्रपूजयेत् तत्र सर्वोत्तमा लक्ष्मी सन्निधत्ते निरन्तरम् दानैरशेषैरखिलैर्व्रतैश्च तीर्थैरशेषैरखिलैर्मखैश्च न तत्फलं विन्दति यद्गणेश सहस्रनाम स्मरणेन सद्यः एतन्नाम्नां सहस्रं पठति दिनमणौ प्रत्यहं प्रोजिहाने सायं मध्यं दिने वा त्रिश्रवणमथवा सन्ततं वा जनो यः स स्यादैश्वर्यधुर्यप्रभवति वचसां कीर्तिमुच्चैस्तनोति दारिद्र्यं हन्ति विश्वं वशयति सुचिरं वर्धते पुत्रपौत्रैः अकिञ्चनोऽप्येकचित्तो नियतो नियतासनः प्रजपंश्चतुरो मासान् गणेशार्चन तत्परः दरिद्रतां समुन्मूल्य सप्तजन्मानुगामपि लभते महतीं लक्ष्मीमित्याज्ञा पारमेश्वरी आयुष्यं वीतरोगं कुलमतिविमलं सम्पदश्चार्तिनाशः कीर्तिर्नित्यावदाता भवति खलु न वा कान्तिरव्याजभव्या पुत्राः सन्तः कलत्रं गुणवदभिमतं यद्यधन्यच्च तत्तन् नित्यं यस्तोत्रमेतत् पठति गणपतेस्तस्य हस्ते समस्तम् ॐ गणञ्जयो गणपतिर्हेरम्बोधरणीधरः महागणपतेर्बुद्धिप्रियः क्षिप्रप्रसादनः अमोघसिद्धिरमृतमन्त्रश्चिन्तामणिर्निधिः सुमङ्गलो बीजमाशा पूरको वरदः कलः काश्यपो नन्दनो वाचा सिद्धोडुण्डिविनायकः मोदकैरेभिरत्रैकविंशत्या नामभिः पुमान् उपायनं तदेद्भक्त्या मत्प्रसादं चिकीर्षति वत्सरं विघ्नराजोऽस्य तथ्यमिष्टात् सिद्धये यस्तौति मद्गतमना ममाराधन तत्परः स्तुतो नाम्ना सहस्रेण तेनाहं नात्र संशयः नमो नमः सुरवरपूजिताङ्घ्रये नमो नमो निरुपममङ्गलात्मने नमो नमो विपुलदयैकसिद्धये नमो नमः करिकलभाननायते किङ्किणी गणरचितचरणः प्रकटितगुरुमितचारुकर्णः मदजललहरी कलितकपोलः शमयतु दुरितं गणपतिनाम्ना इति श्रीगणेशसहस्रनामस्तोत्रं सम्पूर्णम्।